श्री गुरुभ्यो नमः। हरि ओम। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिं आधारं सर्वविद्यानां हयग्रीवमुपास्महे। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीमान् श्रीशारदा भक्तः तर्कवेदान्तकेसरी। विद्यातीर्थयतीन्द्रो मे सन्निधत्तां सदा हृदि। विद्यातीर्थगुरुतं स कराम्भोर्भसम्भवः। भारतीतीर्थयोगीन्द्रः सन्निधत्तां सदा हृदि। ॐ आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेन देवो याति भुवनाति पश्यन् अग्निन्दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनां चतुष्पदामुत च द्विपदाम् निष्क्रीतो यं यज्ञियं भागमेतुराय स्पोषा यजमानस्य सन्तो अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः। अग्निर्मूर्धा दिवः ककुत्पतिः पृथिव्या अयम् अपागुं रेतागुंसि जिन्वति स्योणा पृथिवी भवानृक्षरा निवेशनी यच्छानः शर्म सप्रथा आह क्षेत्रस्य पतिना भयगुं हितेनेव जयामसि। गामश्वं पोषयन्वासनो मृडातिदृशे अधिदेवता प्रत्यधिदेवता सहिताय अङ्कारकाय नमः। प्रवशुक्राय भाणवे भरद्वगुं हव्यं मतिं चाग्नये सुपूतं यो दैव्याणि मानुषा जनो गृह्यन्तर्विश्वाणि विद्मना जिगाति। इन्द्राणी मासु नारिषु सुपत्नी महमश्रवम् न ह्यस्या अपरञ्च न जरसा मरते पतिः। इन्द्रं वो विश्वतस्परिहपामहे जनेभ्यः अस्माकमस्तु केवलः। अधिदेवता प्रत्यधिदेवता सहिताय शुक्राय नमः। आप्याय स्वसमेतु ते विश्वतः सोमवृष्णियं भवावाचस्य सङ्गते अप्सु मे सोमो अब्रवीदन्तर्विश्वाणि भेषजा अग्निं च विश्वशम्भुवमापश्च विश्वभेषजीः। गौरीमिमाय सलिलाणि दक्षत्येकपदी द्विपदी सा चतुष्पदी हष्टापदी नवपदी बभूषी सहस्रा अक्षरा परमेभ्यो मन्न। अधिदेवता प्रत्यधिदेवता सहिताय सोमाय नमः। उद्बुद्ध्य स्वाग्ने प्रतिजागृह्येण मिष्टा पूर्ते सकुं सृजेथामयं च पुनः कृण्वग्स्त्वा पितरं युवाणमन्वातागुंसीत्वयितुं तु मेतम्। इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् समूढमस्य पागुं सुरे विष्णो ररटमसि विष्णो आपृष्ठमसि विष्णोऽस्न्यत्रे एस्थो विष्णोऽस्यूरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा। अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः। बृहस्पते अतियदर्यो अर्हा आद्युमद्विभाति क्रतुमज्जनेषु यद्दीदयच्छवसर्तप्रजात तदस्मासु द्रविनन्देहि चित्रम्। इन्द्रमरुत्वैः पाहि सोमं यथाशार्याते अपि पस्तु तस्य
तव प्रणीति तव शूर शर्मण्णादिवासन्ति कवयस्तु यज्ञाः ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचोभेन आवह स बुद्ध्या उपमा अस्य विष्टा सतश्च योनिमसतश्च विभः अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः शन्नो देवीरभिष्टय आपो भवन्तु पितये संयोरधिस्रवन्तु नः प्रजापते नत्वदेतान्यो विश्वाजातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु भयगस्याम पतयोरयीणाम् इमयमप्रस्तरमाहिसीदाङ्किरोभिः पृथिभिः संविधानः आत्वा मन्त्रा कविशस्तावहन्त्वे नाराजनविषामाधयस्व अधिदेवता प्रत्यधिदेवता सहिताय शनैश्चराय नमः कयाणश्चित्रा भुवदूती सदा वृतः सखा कया सचिष्ठया वृता आयङ्गौ वृष्णिरक्रमी दसनन्मातरं पुनः पितरं च प्रयं सुवः यत्ते देवी निरृतिराबन्धदामग्रीवास्तविचर्यम् इदं ते तद्विष्याम्यायुषोचमध्या तथा जीवः पितुमद्धि प्रमुक्तः अधिदेवता प्रत्यधिदेवता सहिताय राहवे नमः केतुं गृण्वन्न केतवेपेशो मर्या अपेशसे समक्षद्भिरजायथाः ब्रह्मा देवानां पदवी कवीनां ऋषिर्विप्राणां महिषो मृगाणां श्येनो गृध्रानागं स्वधितिर्वणानागं सोमः पवित्रमत्येतिरेभन्न सचित्रचित्रं चतयन्तमस्मे चित्रक्षत्रचित्रतमं वयोधाम् चन्द्रं रयिं पुरुवीरं बृहन्तं चन्द्रचन्द्राभिर्गृणते युवस्व अधिदेवता प्रत्यधिदेवता सहिताय केतवे नमः आदित्यादिनवग्रहदेवताभ्यो नमो नमः हरिः ओम्।